अववक्तारम् अवश्रोतारम् अवधातारम् अवा अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोदवात्तात् अवद्धरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वति सर्वं जगदिदं त्वयि लेमेषति सर्वं जगदिदं त्वयि प्रत्ययति त्वं भुनिरापोनलो निलो नमः त्वं चत्वारि वाक्पदानि

्रह्म पूर्वस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् तमनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तरूपं नादसन्धानं संहितासन्धिः सन्धिः सैषा गणेशविद्या गणकऋषि गायत्री गणपतीर देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति प्रचोदयात् एकदन्तं चतुरहस्तं पाशमं कुशधारिणं रदं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिताङ्गम् रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारुणं मच्युतम् आविर्भूतं च शिष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगि योगिनां वरः नमो व्रातपुते नम गणपते नम प्रमतपते नमस्ते तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः